सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। महताम् उत्तरदायित्वं महत्। भगवान् बुद्धः प्रातःकाले तडागस्य तटे उपविश्य सुखकरं वायुं सेवमानः आसीत्। सरोवरे सद्यो विकसितानां कमलानां सौन्दर्यम् आस्वादमानः सः तदेकचित्तः अभवत्। तत् कमलसौन्दर्यं दृष्ट्वा स्वस्थाने शान्ततया उपवेष्टुं न शक्तवान् सः। झटिति उत्थाय सः तडागं प्रविश्य समीपस्थस्य पुष्पस्य सुगन्धस्य आस्वादनम् आरब्धवान्। सुगन्धेन काचित् सात्विकी तृप्तिः बुद्धेन प्राप्यमाणा आसीत्। तावता तत्र देवकन्या काचित् प्रत्यक्षा भूत्वा बुद्धम् अवदत्, किमपि मूल्यम् अदत्त्वा पुष्पस्य गन्धम् आजिघ्रति खलु भवान्? एतत् चौर्यम्। भवता पुष्पगन्धः चोरितः इति। देवकन्यायाः वचनेन तथागतः स्तब्धः जातः। तावता अन्यः कश्चन जनः तडागं गत्वा बहूनां कमलपुष्पाणां निर्दाक्षिण्यम् उत्पाटनम् आरब्धवान्। बहुकालं यावत् तस्य क्रौर्यं प्राचलत्, किन्तु केनापि सः जनः न अवरुद्धः। तत् दृष्ट्वा बुद्धः देवकन्याम् अपृच्छत्, देवी, मया पुष्पसुगन्धः आघ्रातः, पुष्पाणां स्पर्शः नाशनं वा न कृतं, तथापि मां चोरम् उक्तवती भवती। किन्तु सः जनः तु निर्दयतया बहूनि पुष्पाणि उत्पाट्य तडागं मलिनमपि अकरोत्। तम् उद्दिश्य भवत्या न किमपि उक्तम्। एवं किमर्थम्? तदा देवकन्या उक्तवती, हे तपस्विन्, लोभतृष्णादिभिः अभिभूताः सांसारिकाः धर्माधर्मयोः भेदं न जानन्ति। अतः धर्मरक्षणस्य भारः अपि तेषु आधिक्येन न भवति। किन्तु ये धर्मपरायणाः सद् असतोः ज्ञातारः च स्युः, ये च पावित्र्यं प्राप्तुं यतमानाः स्युः, तेषाम् अल्पा अपि मार्गभ्रष्टता भवति महते पातकाय। भवान् तु तथागतबुद्धः, भवता आधिक्येन जागरूकता वोढव्या। महताम् उत्तरदायित्वम् अपि भवति महत् एव इति। तस्याः वचनं श्रुतवता बुद्धेन स्वलोपः अवगतः। पश्चात्तापेन तस्य शिरः अवनतं जातम्।